अथ रुद्राष्टाध्यायी प्रथमोऽध्यायः। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो ममाहमजानि गर्भधमात्मजासि गर्भधम् गायत्री त्रिष्टुब्जगत्यनुष्टुपङ्क्त्या सह बृहत्युष्णीहाककुप्सूचिभिः शम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च सछन्दाः शुचिभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दसावृताः सह प्रमारुखयः सप्तदेव्याः पूर्वेहां पन्थामनुदृश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदयति दैवन्तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिकाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्युपशोमनिखिनो यज्ञे कृण्वन्ति विदथे कुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः साम यजुगुंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिन्गुंसितगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानि धिवजन्मनुख्यान्ये नियते विशुर्भिर्वाजिनैव रत्प्रतिष्ठं यदजिरञ्जभिष्टं तन्मे मनः शिवसङ्कल्पमस्तु इति रुद्रे प्रथमोऽध्यायः।